सहस्रं 30स्तबकम्। कृतेन सा निसर्गतो धृतेन नित्यमानने सितेन शीतशैलजास्मितेन शं तनोतु मे प्रतिक्षणं विनश्वरा नये विसृज्य गोचरान् समर्चयेश्वरीं मनो विविच्य विश्वशायिनीं विशुद्धदर्पणेन वा विधारिते हृदाम्ब मे अयि प्रयच्छ सन्निधं निजेव पुष्यगात्मजे पुरस्य मध्यमाश्रितं सितं यदस्ति पङ्कजम् अजाण्डमाल्यमस्तु ते सुरार्चिते तवासनम् अखण्डधारया द्रवन्नवेन्दुशेखरप्रिये मदीयभक्तिजीवनं दधातु तेऽम्बपाद्यताम् विवासनौघमानसप्रसादतोऽयमम्ब मे समस्तराग्निहस्तयोरनर्घमर्घ्यमस्तु ते महेन्द्रयोनिचिन्तनाद्भवन् भवस्य वल्लभे महोरसोरसस्त्वया निपीयतां विशुद्धये सहस्रपत्रपङ्कजद्रवत्सुधाजलेन सा सहस्रपत्रलोचना पिनाकिनोऽभिषिच्यते ममार्जितं यदिन्द्रियैः सुखं सुगात्रि पञ्चभिः तदम्ब तुभ्यमर्पितं सुधाख्यपञ्चकायताम् वसिष्ठगोत्रजन्मना द्विजेन निर्मितं शिवे इदं शरीरमेव मे तवास्तु दिव्यमंशुकम् विचित्रसूक्ष्मतन्तुभृन्ममेयमात्मनाडिका सुखप्रबोधविग्रहे मखोपवीतमस्तु ते महद्विचिन्वतो मम स्वकीयतत्त्ववित्तिजम् इदं तु चित्तसौरभं शिवे तवास्तु चन्दनम् महेशनारिनिश्वसन् तथा अयं वुच्छ्वसन् सदा तवानिशं समर्चको ममास्तु जीवमारुतः विपाककालपावकप्रदीप्तपुण्यगुग्गुलुः सुवासनाख्यधूपभृद्भवत्वयं ममाम्बते गुहावतारमौनिना मयीश्वरि प्रदीपिता इयं प्रबोधदीपिका प्रमोददायिकास्तु ते इमा मयि प्रियत्प्रियां महारसा महाकृतिं निवेदयामि भुज्यतामियं त्वया निरामये सरस्वती सुधायते मनो दधाति पूगतां हृदेव पत्रमम्बिके त्रयं समेत्यते अर्प्यते निनीलतो यदान्तरे विराजमानविग्रहा निजा विभूतिरस्तु ते तटिल्लता प्रकाशिका स्वरोऽयमन्तरम्बिके द्विरेफवत्स्वरन् सदा ममाभिमन्त्र्यधीसुमं ददाति देवि तेऽङ्घ्रये तवार्चनं निरन्तरं यतो विधातुमन्यमस्म्यहम् न विश्वनाथपत्नि ते विसर्जनं विधीयते वियोग इन्दुधारिणा न चेह विश्वनायिके मदम्बसोत्रराजते तटिल्लथा शिखान्तरे इदं शरीरमेककं विभाव्य नव्यमन्दिरं विहारमत्र सेश्वरा भवानि कर्तुमर्हसि जडेष्विवालसेष्विव प्रयोजनं न निद्रया विहर्तुमेव याच्यसे हृदीश सद्मराग्निमे अयं तवाग्रिमः सुतः श्रितो मनुष्यविग्रहं
तनूजवेश्मसौष्ठवं मृडानि पश्य कीदृशम् गणेशितिर्महाकवेरसौ प्रमाणिकावली मनोऽम्बुजे महेश्वरि प्रपूजनेषु शब्द्यताम्। इति श्रीभगवान् महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे त्रिशंसस्तबकः।